ओम श्री गुरुभ्यो नमः हरिः ओम ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोदधस्सीदसादनम् महागणपतये नमः शञ्च मे मयश्च मे प्रियञ्च मेऽनु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वम् च मे नमित्तम् च मे भयम् च मे सुगम् च मे शयनम् च मे सूषा च मे सुदिनम् च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवकुतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवम् बभूवते धनुः शिवाशरुद्या यातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरु माहिगुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिच्छगदयक्ष्मगुंसुमना असत् अध्यवोचदधिवक्ताम् प्रथमो दैव्योऽभिषग् अहेगिश्च सर्वान् जम्भयन्त् सर्वा आश्रयातु धान्यः असव्यस्ताम्रो अरुणवुत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैश्वागुम् हेडयीमहे असव्योपसत्पतिनीलग्रीवो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्त्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मीयोर्ज्याम् याश्च देहस्त इषवः पराता भगवो वप अवतद्य धनुस्त्वगुम् सहस्राक्षशतेषु हे निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिदे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधस्तवारे अस्मन्निधे हितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवावे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः स्वस्मिन् च रायत्कृषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानान् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम्
पदयेन नमो नमो रुद्राय ताभिरे क्षेत्राणाम् पदये नमो नमः सूताय हन्त्याय वनानाम् पदये नमो नमो रोहिताय स्थपदये वृक्षाणाम् पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पदये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पदये नमो नमः कृत्स्नभीताय धावते सत्त्वनाम् पदये नमः नमः सहमानाय निर्व्याधिनाद्याधिनीनान् पतये नमो नमः ककुभाय निषङ्गिणेस्तेनानाम् पतये नमो नमो निषङ्गिण इषु धिमते पस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सिकाविभ्यो जिघागुंसद्भ्योमुष्णताम् पतये नमो नमो सिमद्भ्यो नक्तञ्चरस्भ्यः प्रकृन्तानाम् पतये नमो नम उष्णेषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च भो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्त्यद्भ्यो विध्यद्भ्यश्च भो नमो नम आसीनेभ्यः शयानेभ्यश्च भो नमो नम स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यः सभापदिभ्यश्च भो नमो नमो